नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाज्याय च नमः षष्ठ्याय फेन्याय च नमः गत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिराय च क्षयणाय च नमः कपर्दिने पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेक्याय नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः सुष्ट्याय च हरित्याय च नमो लोप्याय चोलप्याय च शूर्म्याय च नमः पर्ण्याय च पर्णसद्याय च नमोपगुरमाणाय च विघ्नते च नमः आख्यदते च प्रख्यदते च नमो वक्किरिकेभ्यो देवानागुहृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः निर्हतेभ्यो नमामिवत्केभ्यः सजोषसेमावर्धन्तु वाङ्गिरः द्युम्नैर्वाजिभिरागतम् वाजिश्च मे प्रसवश्च मे प्रियतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च पानश्च मे व्यानश्च मे शुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रश्च मे दक्षश्च मे बलञ्च मे ओजश्च मे सहश्च मे आयुश्च मे जरा च मे आत्मा च मे तनूश्च मे शर्म च मे वर्म च मे च मे परोगुंश च मे शरीराणि च मे ज्येष्ठ्यं च मे आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे म्भश्च मे जेमा च मे महिमा वरिमा च मे प्रतिमा च मे वर्त्मा च मे द्राभिया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे जगच्च मे धनं च मे वशिश्च मे त्विषिच्च क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मे रुद्धं च मे रुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे अगुंशश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च मे उपागुंशश्च मे अन्तर्यामश्च मे ऐन्द्रवाजवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे आग्रेणश्च मे वैश्वदेवश्च ध्रुवश्च मे वैश्वानरश्च मे ऋतुग्राश्च मे जिग्राह्याश्च इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च पात्नीवतश्च मे हार्योजनश्च मे यद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे सुजश्च मे चमसाश्च मे ग्रावाणश्च मे श्वरवश्च मे परवाश्च मे धिजवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतवृक्ष मे आधवनीयश्च मे आग्नेयश्च हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च प्रजिताश्च मे वभृतश्च मे स्वगाः